पञ्चत्रिंशम् सम्भाषणम् पदकथन क्रीडा भोः छात्राः अत्र आगच्छत मण्डलाकारेण उपविशत शीघ्रम् आगच्छन्तु अधिकसमयं यावत् क्रीडाम रमे त्वम् पङ्क्तौ उपविश भीम अग्रे आगच्छ युवां किञ्चित् अपसरतम् आर्ये अहं कुत्र उपविशामि त्वं किमर्थं विलम्बं करोषि शीघ्रं हेमलतायाः पार्श्वे उपविश आर्ये का क्रीडा कः नियमः शृण्वन्तु अहम् एकं शब्दं वदामि

तस्य शब्दस्य प्रत्यक्षरम् एकः शब्दः इति सर्वे वदन्तु क्रीडन्तु अहमिदानीमेव आगच्छामि